परमं पदगुं सदा पश्यन्ति सूरयः दिवे वचक्षुरा ततः ्यानन्तराय सर्वस्तोमोऽधिरात्रमहद्भवति सर्वस्याद्यै सर्वमेव सख्यै च धीमहि तन्नो धरा प्रचोदयात् लभाय धीमहि तन्नो रामचन्द्र प्रचोदयात् विद्महे रामप्रियायै धीमहि तन्नः सीता प्रचोदयात् हरिः ॐ सर्षः पातु नक्तम् विज्योति च बृहता भात्यग्निराविर्विश्वानि कृणुते महित्वा सान्ध्ये अहं मम नाम ह्येर्नयो वेद न बहवो विदुः वर्चसापि न पृथिवी सूर्येणोत्तभिताद्यौः तिशीयां पश्यामो वा ते तान्नियच्छे ममोर्वोः वेदवैवान्नामधेयं जिगीवाङ्गपराजितम् प्रजां च बह्वीमाशासे राष्ट्रं चेन्द्राभिरक्षितम् विदुषीवान्नामधेयमश्विना सारघं मधु सूर्य इव चक्षुर्भूतानां प्रजां धारयतं महि रयिं धारयतं महि शतपाशां वितनोम्यूरुभ्यां जघनेन च तस्मिन्यो बध्यते बन्धे समे अस्त्वन्यक्षकः हरिः ॐ ஏற்கும் பர
ரமணிகாட்டம் வேதமனைத்தக்கம் வித்தாகும் கோதை தமிழ் ஐயைந்தும் ஐந்தும் மயாபமானை ஐயாம் ஜோபா சரபுரமே.